वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते कृतज्ञतां सुस्वागतं स्वागतं च विनिवेदयामि। लघुशब्देन्दुशेखर ग्रन्थस्य कारक प्रकरणम् आधृत्य अधुना चर्चा करिष्यते। आलोच्य सूत्रं भवति गति बुद्धि प्रत्ययवसानार्थ शब्द कर्म अकर्मकाणाम् अणिकर्तासणौ इति। एतत्तु त्रयोदश पत्रं भवति। पाठस्य मुख्यांशाः भवन्ति सूत्रार्थ प्रदर्शनं, शब्द कर्म इत्यत्र कर्म पदस्य अर्थ निरूपणं, गतिबुद्धि सूत्रस्य विध्यर्थत्वं, गतिबुद्धि सूत्रस्य नियमार्थत्वं, अण्यन्तानां ग्रहणस्य प्रयोजनम्। आदौ उपक्रमः। पाणिनीय व्याकरणे द्विविधः कर्ता विवेचितः, शुद्धकर्ता, हेतुकर्ता अर्थात प्रयोजक कर्ता। स्वतंत्र कर्ता इति सूत्रेण विहिता कर्तृसंज्ञा शुद्धकर्ता भवति। क्रियाजनेन यः स्वतंत्रः स कर्ता। उदाहरणं यथा मया हरिः सेव्यते। अत्र वाक्ये मया भवति कर्तृपदम् एवं च कर्तृकरणयोः तृतीया इति सूत्रेण तृतीया विभक्तिः। अपरः प्रयोजककर्ता अथवा हेतुकर्ता इति। तत्प्रयोजक हेतुश्च इति सूत्रेण विहिता एषा संज्ञा। उदाहरणं यथा कार्यते हरिणा इति। स्वतन्त्रस्य प्रयोजकः यः अर्थः तदकारकं हेतुसंज्ञं भवति। चकारात् कर्तृसंज्ञम् अपि। कौण्डभट्टेन कर्तुः त्रिविधत्वं स्वीकृतं। शुद्धकर्ता, प्रयोजककर्ता, कर्मकर्ता च इति। कर्मकर्तुः उदाहरणं गमयति कृष्णं गोकुलम्। अत्र अणौ यः कर्ता अणौ अवस्थायां सः कर्मसंज्ञको भवति, अतः कर्मकर्ता इत्युच्यते। एतदर्थं गति बुद्धि प्रत्यवसानार्थ शब्द कर्म कर्मकाणाम् अणिकर्तासणौ इति सूत्रं प्रणीतं पाणिनिना। अधुना सूत्रार्थः विविच्यते। गतिश्च बुद्धिश्च प्रत्ययवसानं च गति बुद्धि प्रत्ययवसानानि तानि अर्थाः येषां धातूनां ते गति बुद्धि प्रत्ययवसानार्थाः धातवः। शब्दः कर्म येषां ते शब्दकर्माणः। अविद्यमानं कर्म येषां ते अकर्मकाः। गति बुद्धि प्रत्ययवसानार्थाश्च शब्दकर्माणश्च अकर्मकाश्च ते गति बुद्धि प्रत्यवसानार्थ शब्द कर्म अकर्मका तेषां गति बुद्धि प्रत्यवसानार्थ शब्द कर्म अकर्मकाणां। न अणिः अणिः अणौ कर्ता अणिकर्ता। गति बुद्धि प्रत्यवसानार्थ शब्द कर्म अकर्मकाणाम् इति षष्ट्यन्तं पदम्। अणिकर्ता प्रथमान्तं पदं, सप्रथमान्तं, णौ सप्तम्यन्तं। अत्र सूत्रे चत्वारि पदानि सन्ति। कारके इति अधिकारो वर्तते। कर्तुरीप्सिततमं कर्म इति सूत्रात् कर्मपदम् अनुवर्तते। गति बुद्धि प्रत्यवसानार्थ शब्द कर्म अकर्मकाणाम् अणिकर्तासणौ इत्यत्र अर्थशब्दो वर्तते। द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते इति न्यायेन
अर्थशब्दः प्रत्येकम् अन्वेति। एवं च अत्र अर्थशब्दस्य प्रत्येकम् अन्वये गत्यर्थकाः ये धातवः बुद्धिः ज्ञानम्, अतः ज्ञानार्थकाः ये धातवः प्रत्यवसानं नाम भक्षणम् इति भक्षणार्थकाश्च ये धातवः तेषां गति बुद्धि प्रत्यवसानार्थपदेन ग्रहणं भवति। शब्दकर्म इत्यत्र कर्मपदस्य अर्थनिरूपणम्। अत्र शब्दकर्म इति शब्दरूपं कर्मकारकम् एव अत्र कर्मपदेन ग्रहणं, किन्तु करोति कर्तृकर्मादि व्यपदेशान् यत् तत् कर्म क्रिया इति न गृह्यते। कर्म शब्दो द्विविधः, कारकत्वव्याप्य कर्मकारकपरः, यौगिक व्युत्पत्त्या क्रियापरश्च। अत्र तु कारकपरः कर्म शब्दः गृह्यते। कर्मपदस्य कारकपरत्वे प्रमाणं प्रस्तूयते। यदि अत्र कर्मपदेन क्रियायाः ग्रहणं स्यात् तर्हि सूत्रे अर्थशब्दात् पूर्वमेव शब्दं पठेत्, अर्थात् शब्दकर्मकम् इति पदस्य स्थाने शब्दार्थः इति उक्ते लाघवं स्यात्। शब्दकर्मपद उपादान सामर्थ्यात् शब्दकर्मक धातूनां ग्रहणं भवति, किन्तु शब्दक्रियार्थक धातोः ग्रहणं न भवति। कर्मपदं शब्दाधिक्यात् अर्थाधिक्यम् इति कर्मकारकपरम् एव। एवं च कर्मशब्दस्य क्रियार्थः अकृत्रिमः, कर्मसंज्ञारूपार्थः कृत्रिमः। अतः कृत्रिम अकृत्रिमयोः कृत्रिमस्य एव ग्रहणम् इति परिभाषया शब्दकर्मपदं शब्दकर्मसंज्ञकम् इति अर्थः। शब्दकर्माक अर्थस्वीकारात् एव देवदत्तः यज्ञदत्तं ह्वयति, देवदत्तः यज्ञदत्तं क्रन्दति, तम् अन्यः प्रेरयति इत्यत्र अण्यन्तावस्थायां यः कर्ता अण्यन्तावस्थायां तस्य कर्मसंज्ञा न भवति। अतः अन्यः देवदत्तेन यज्ञदत्तं क्रन्दयति इति प्रयोगः सुपपन्नः। अनयोः शब्दार्थकत्वे अपि शब्दः कर्मकारकम् येषाम् इति एतादृशः अर्थः अत्र नास्ति। अणौ यः कर्ता स अणौ इत्यस्य तात्पर्यकथनम्। अणौ णिचि अनुत्पन्ने यः प्रयोज्यः कर्ता सः प्रयोज्यकर्ता। अणौ णिचि उत्पन्ने ण्यन्ते कर्मपदवान् भवति इति सामान्यार्थः। उभयत्र णिच्पदेन हेतुमति च सूत्रेण विहितः णिचेव ग्रहणीयः। तथा च अनुत्पन्ने णिचि शुद्धधातुवाच्यां क्रियां प्रति यः कर्ता स ण्यन्तधातुवाच्यां क्रियां प्रति कर्मसंज्ञः स्यात् इति अर्थः। अतः अत्र णिच् हेतुमत् णिजेव सः णौ इत्यत्रापि स एव व्याख्यानात् इति नागेशेन प्रतिपादितं लघुशब्देन्दुशेखरे। अतएव भक्ष्येः अहिंसार्थस्य न इति निषेधः चरितार्थ। यथा देवदत्तः ओदनं भक्षयति तं यज्ञदत्तः प्रेरयति इत्यत्र स्वार्थिकण्यन्तः भक्षिधातुः। यतः अयं चुरादिगणीय धातुः तस्य कर्ता देवदत्तः अण्यन्तावस्थायां कर्ता न भवति देवदत्तः। अतः कर्मसंज्ञायाः प्राप्तिरेव नास्ति। तथा च भक्ष्येः अहिंसार्थस्य न इति वार्तिकेन स्वार्थिकण्यन्तभक्षिधातुः
यः कर्ता तस्य कर्म संज्ञायाः निषेधः व्यर्थः स्यात्। अतः व्यर्थीभूय ज्ञापयति यत् उभयत्र णिच् पदेन हेतुमत् णिजेव इति। गतिबुद्धि सूत्रस्य विध्यर्थत्वं निरूप्यते। अधुना देवदत्तं ग्रामं गमयति इत्यादौ णिजन्तस्थले ण्यन्तगमि धातुः संयोगानुकूल व्यापारानुकूल व्यापारार्थः। अत्र प्रधानीभूत व्यापार प्रयोज्य फलाश्रयत्वात् अण्यन्तकर्तुः देवदत्तस्य कर्तृरीप्सिततमं कर्म इति सूत्रेण कर्म संज्ञा प्राप्नोति। एवं च व्यापाराश्रयत्वात् कर्तृसंज्ञा अपि प्राप्नोति। कर्तृसंज्ञां विना कर्म संज्ञा न संभवति। कर्म संज्ञापेक्षया कर्तृसंज्ञा परा भवति। कर्तृसंज्ञा कर्म संज्ञायाः उपजीव्या भवति। कर्तृसंज्ञायाम् उद्देश्य कर्तृसंज्ञायाम् उद्देश्यत्वरूपं प्राधान्यम् अस्ति। कर्म संज्ञायाः प्राक् कर्तृसंज्ञा उपतिष्ठते। अतः पूर्वोपस्थितिकत्वात् कर्तृसंज्ञायाः अन्तरङ्गत्वमपि वर्तते। तथा च परत्वात् उपजीव्यत्वात् अन्तरङ्गत्वात् उद्देश्यतरूपार्थ प्राधान्यात् च कर्म संज्ञां बाधित्वा कर्तृसंज्ञा भवति। अतः कर्तृसंज्ञां बाधित्वा गतिबुद्धि सूत्रेण देवदत्तादेः कर्म संज्ञा विधीयते। तथा च गतिबुद्धि सूत्रस्य विध्यर्थत्वं सुपपन्नम् इति प्राचीनाः वैयाकरणाः प्रतिपादयन्ति। तदुक्तं प्रौढमनोरमायां दीक्षितेन परत्वात् उपजीव्यत्वात् अन्तरङ्गतयापि च प्रयोज्यस्य वस्तु कर्तृत्वं गत्यादेः विधिता उचिता इति। विध्यर्थत्वे भाष्य प्रमाणम् उपस्थाप्यते। आकडारादेका संज्ञा इति सूत्रे भाष्ये आकडारात् परं कार्यम् इति पाठे गतिबुद्ध्यादीनां ण्यन्तानां कर्मकर्तृ संज्ञाम् अपि प्राप्नोति। आरभ्य सामर्थ्यात् च कर्म संज्ञा परत्वात् च कर्तृसंज्ञा प्राप्नोति इति उक्तम्। अत्र आरभ्य सामर्थ्यात् इत्यस्य गत्यादि सूत्रस्य आरभ्य सामर्थ्यात् इति अर्थः। अत्र सूत्रे आरंभ सामर्थ्यात् इति उक्तिः गत्यादि सूत्रस्य विध्यर्थत्वं सूचयति। अस्य नियमार्थत्वे तो पाचयति ओदनं देवदत्तेन इत्यादौ देवदत्तस्य कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्म संज्ञा प्राप्नोति। प्राप्त कर्म संज्ञायाः व्यावृत्त्यर्थं गत्यादि सूत्रं चरितार्थम्। अतः आरंभ सामर्थ्यात् इति भाष्योक्तिः असंगता स्यात्। गतिबुद्धि सूत्रस्य नियमार्थत्व यद्यपि कर्तृसंज्ञायां परत्वम् अन्तरङ्गत्वम् उद्देश्यत्वलक्षणम् अर्थप्राधान्यं प्रयोज्य व्यापारे अस्ति, तथापि शब्द प्राधान्यं कर्म संज्ञायाम् अस्ति। अतएव प्राधान्यं सर्वतो बलवत् इति नियमेन कर्तृसंज्ञां बाधित्वा कर्म संज्ञा भवति। ण्यन्तस्थलीय शब्दबोधे अन्य अनधीन व्यापारस्य अर्थात् प्रधानीभूत व्यापारस्य
तत्प्रयुक्तस्य कर्म संज्ञा भवति। प्रधानीभूत व्यापाराधीन व्यापारस्य तत्प्रयुक्तस्य कर्तृसंज्ञा भवति। कर्तरीप्सिततमं कर्म इति सूत्रं तु सामान्यं कर्म संज्ञा विधायकं सूत्रं। तेन सामान्येन प्रयुज्य कर्तुः कर्म संज्ञा प्राप्नोति। अतः गतिबुद्धि इत्यादिना सूत्रेण प्राप्ता कर्म संज्ञा नियम्यते। इत्थं गतिबुद्धि सूत्रस्य नियमत्वं प्रतिपादितं। सर्वापेक्षया बलवतो जनकत्व रूपस्य अन्य अनधीनत्व लक्षणस्य च अर्थ प्राधान्यस्य शब्द प्राधान्यस्य च कर्तृव्यापारे सत्वात् तदनुरोधि कर्मत्वस्य प्राप्त्या गुणबुद्धि सूत्रं नियमार्थम एव इति नागेशेन प्रतिपादितम्। भाष्य वचनस्य संगतिः प्रदर्श्यते। अधुना आकरादेका सूत्रे भाष्ये आरंभ सामर्थ्यात् इति उक्तम्। अनेन विध्यर्थत्वम् इति यत् प्रतिपादितं तत्तु न समीचीनं। वस्तुतः आरंभ सामर्थ्यात् इत्यस्य नियमार्थ गत्यादि सूत्र आरंभ सामर्थ्यात् इति अर्थ अथवा ण्यंत धातु विषय कर्तृ इति सूत्र आरंभ सामर्थ्यात् इत्यर्थ स्वीकारे गतिबुद्धि सूत्रस्य विध्यर्थत्वं न संभवति। नियमार्थत्वे भाष्य प्रमाणम् उपस्थाप्यते। हेतुमती च इति सूत्रे भाष्ये प्रयोजक व्यापारस्य निजवाच्यत्वे प्रयोजक व्यापारेण प्रयोज्य व्यापारस्य ईप्सितत्वेन कर्तुरीप्सिततमं कर्म इति सूत्रेण पाचयति ओदनं देवदत्तेन इत्यत्र कर्मत्वम् आशंक्य गतिबुद्धि सूत्रस्य नियमार्थत्वं प्रदर्शितम्। एवं च नियम शरीरम इत्थं भवति। निजर्थ व्यापार प्रयोज्य व्यापाराश्रयस्य अणौ यः कर्ता तस्य अणौ कर्म संज्ञा भवति इति चेत् सूत्रोपातार्थ गत्यादीनाम एव गत्यादि धातु योगे प्रयोज्यस्य कर्मत्व शक्तिमत्वं पाचयत्यादि योगे तु कर्तृत्व शक्तिमत्वम् एवेति ज्ञातव्यम्। नियमार्थत्वे भर्तृहरिमतं प्रदर्श्यते। अधुना गुणक्रियायां स्वातन्त्र्यात् प्रेषणे क्रमतांगतः नियमात् कर्म संज्ञायाः स्वधर्मेण अभिधीयते इति भर्तृहरिकारिकायां नियमात् इति उक्तम्। गुणक्रियायां नाम अण्यन्तगमादि क्रियायां स्वातन्त्र्येण तस्य कर्तृसंज्ञा प्राप्नोति। किन्तु प्रधानीभूत ण्यन्त क्रिया योगे तदनुरोधित कर्मत्वस्य एव युक्तत्वात् कर्मत्वस्य प्राप्तिर्भवति। अतः गत्यादि सूत्रस्य नियमार्थतया कर्म संज्ञायाः अप्रवृत्तिः स्यात्। तेन स्वधर्मेण कर्तृधर्मेण तृतीया विभक्ति रूपेण पाचयति ओदनं देवदत्तेन इत्यादौ अभिधीयते इति कारिकार्थः। अनेन गतिबुद्धि सूत्रस्य नियमार्थत्वं स्वीकृतं भर्तृहरिणा। गतिबुद्धि सूत्रस्य उदाहरणानि प्रस्तूयन्ते। अस्य सूत्रस्य उदाहरण विषये सिद्धांत कौमुद्याम् एकः श्लोको वर्तते। तथा हि शत्रून् अगमयत् स्वर्गं
वेदार्थम स्वानवेदयत् आसयात् चमृतम देवान् वेदम अध्यापयत विधिम आसयत सलिले पृथ्वीं यः समे श्रीहरेर्गतिः। अनेन श्लोकेन सर्वेषां धातूनाम् उदाहरणं प्रदत्तम्। गत्यर्थक धातूनाम् उदाहरणं शत्रूनगमयत् स्वर्गम्। अणिजन्तावस्थायां शत्रवः स्वर्गम् अगच्छन् इति वाक्यस्वरूपम् आसीत्। अत्र शत्रवः प्रयोज्यकर्ता, तस्य इष्टतमं कर्म भवति स्वर्गम्। अगच्छन् इति क्रियापदं श्रीहरिः प्रयोज्यकर्ता। शत्रवः स्वर्गम् अगच्छन् तान् श्रीहरिः प्रैरयत् इति शत्रून् स्वर्गम् अगमयत् इति। अगच्छन् इति अण्यन्तरूपस्य ण्यन्ते हेतुमति च इति णिचि अगमयत् इति रूपम्। अगच्छन् बहुवचने वर्तते, अस्याः कर्ता शत्रवः बहुवचने, परन्तु णिजन्तवाक्ये कर्ता हरिः, अतः तदनुरोधात् अगमयत् इत्यत्र एकवचनम्। गत्यर्थक धातु योगे प्रयोज्यकर्तुः शत्रुः गतिबुद्धिसूत्रेण कर्म संज्ञायां द्वितीया विभक्तौ शत्रून् इति रूपम्। इत्थं शत्रून् स्वर्गम् अगमयत् इति वाक्यं सम्पन्नम्। बुद्ध्यर्थक धातूनाम् उदाहरणं बुद्ध्यर्थकः नाम ज्ञानार्थकः। अस्य उदाहरणं भवति वेदार्थं स्वान् अवेदयत् स्वे वेदार्थम् अविदुः इति अणिजन्तावस्थायाः वाक्यस्वरूपम्। अत्र बुद्ध्यर्थकः विदज्ञाने इति धातुः वर्तते। आवरणभङ्गानुकूल व्यापारः विद्धात्वर्थः। आवरणम् अज्ञानम्। अत्र स्वशब्दः आत्मीयार्थः। व्यापारजनकत्वेन स्वे इत्यस्य कर्तृत्वम्, अर्थात् अत्र प्रयोज्यकर्ता स्वे इति कर्तुः इष्टतमं कर्म वेदार्थम् अविदुः क्रिया। स्वे वेदार्थम् अविदुः तान् श्रीहरिः प्रैरयत् इति स्वान् वेदार्थम् अवेदयत्। अत्र लङ्लकारे अविदुः इति। अस्य ण्यन्तत्वे हेतुमति च इति णिचि अवेदयत् इति। प्रयोज्यकर्ता स्वे इति बहुवचने वर्तते, अतः अविदुः बहुवचनान्तम् आसीत्, परन्तु प्रयोजककर्ता श्रीहरिः इति एकवचने वर्तते, अतः णिजन्ते अवेदयत् इति एकवचनान्तम्। अत्र बुद्ध्यर्थक धातु योगे गतिबुद्धिसूत्रेण प्रयोज्यकर्तुः स्वे इत्यस्य कर्म संज्ञायां द्वितीया विभक्तौ बहुवचने स्वान् इति निष्पन्नम्। तथा च श्रीहरिः स्वान् वेदार्थम् अवेदयत् इति वाक्यं निष्पन्नम्। प्रत्यवसानार्थक धातूनाम् उदाहरणं प्रत्यवसानार्थकः भोजनार्थकः। अस्य उदाहरणम् आशयच्चामृतं देवान् इति। देवाः अमृतम् अस्नन् इति अणिजन्तावस्थायाः वाक्यस्वरूपम्। अत्र वाक्ये देवाः इति कर्तृपदं, तस्य इष्टतमं कर्म अमृतम्, आस्नन् इति क्रियापदम्, अश्भोजने इति धातोः लङ्लकारे प्रथमपुरुष बहुवचने रूपम्। श्रीहरिः प्रयोजककर्ता। देवाः अमृतम् अस्नन् तान् श्रीहरिः प्रैरयत् इति देवान् अमृतम् आशयत्। अत्र प्रत्यवसानार्थक धातु योगे गतिबुद्धिसूत्रेण प्रयोज्यकर्तुः देवाः इत्यस्य कर्मसंज्ञायां द्वितीया विभक्तौ बहुवचने देवान् इति जातम्। तेन श्रीहरिः देवान् अमृतम् आशयत् प्रयोगः साधुः।
शब्दकर्मक धातूनाम् उदाहरणम् शब्दकर्मकं शब्दरूपं कर्मकारकम् अस्य उदाहरणं वेदम् अध्यापयत् विधिं विधिः वेदम् अध्येत इति अणिजन्तवाक्यरूपम् अत्र विधिः कर्ता वेदं कर्म अध्येत क्रिया अधिपूर्वकात् इङ् अध्ययने इति धातोः लङ् लकार प्रथम पुरुषैकवचने रूपम् अध्येत इत्यस्य ण्यन्ते अध्यापयत् इति रूपम् श्रीहरिः प्रयोजककर्ता विधिः वेदम् अध्येत तं श्रीहरिः प्रैरयत् इति विधिं वेदम् अध्यापयत् अत्र शब्दकर्मक धातुयोगे गतिबुद्धि सूत्रेण प्रयोज्य कर्तुः विधि इत्यस्य कर्मसंज्ञायां द्वितीया विभक्तौ विधिम् इति तेन वेदम् अध्यापयत् विधिम् इति वाक्यं साधु। अकर्मक धातूनाम् उदाहरणम् अकर्मक देश कालादि भिन्नं कर्म यत्र न संभवति तत् अकर्मकम् अस्य उदाहरणम् आशयत् सलिले पृथ्वीं पृथ्वी सलिले अस्त इति अणिजन्तावस्थायां वाक्यम् आसीत् अत्र वाक्ये पृथ्वी कर्ता सलिले इति अधिकरणम् अस्त क्रियापदम् अत्र आश् उपवेशने धातुः अकर्मकः अतः इष्टतमं कर्म नास्ति अस् धातुः लङ् लकार प्रथम पुरुषैकवचने अस्त इति रूपम् पृथ्वी सलिले अस्त तां श्रीहरिः प्रैरयत् इति पृथ्वीं सलिले आशयत् आस्त इत्यस्य णिजन्ते आशयत् इति रूपम् अत्र अणिजन्तकर्तुः पृथ्वी इत्यस्य अकर्मक धातुयोगे गतिबुद्धिसूत्रेण कर्मसंज्ञायां द्वितीया विभक्तौ पृथ्वी इति निष्पन्नम् तेन पृथ्वीं सलिले आशयति इति प्रयोगः उपपन्नः। सूत्रे गत्यादिपद उपादानस्य प्रयोजनं विवेच्यते देवदत्तः ओदनं पचति तं पचन्तं देवदत्तं अन्यः प्रेरयति अत्र अन्यः प्रयोजककर्ता देवदत्तः प्रयोज्यकर्ता ओदनं कर्म पचति क्रियापदं पचति इत्यस्य णिजन्ते पाचयति इति रूपम् सिद्ध्यनुकूल व्यापारानुकूल व्यापारः ण्यन्त पचि धात्वर्थः अत्र गत्यादि धातूनां योगाभावात् गतिबुद्धिसूत्रेण देवदत्तस्य कर्मसंज्ञा न भवति गत्यादि धातुयोगे प्रयोज्यस्य कर्मत्वशक्तिमत्वम् अस्ति णिजन्त पचि धातुयोगे प्रयोज्यकर्तुः देवदत्तस्य कर्मत्वशक्तिमत्वं नास्ति किन्तु कर्तृत्वशक्तिमत्वम् एव अस्ति एवं च अनुक्ते कर्तरि तृतीया इति नियमेन देवदत्तपदे तृतीया विहिता अण्यन्तपद उपातस्य फलं प्रस्तूयते सूत्रे णिच् प्रत्ययोधकं पदमस्ति प्रत्ययग्रहणे इति परिभाषया तदादि तदन्तरूपस्य उपस्थितिः भवति तदादि शब्दस्वरूपं विशेष्यं णिजीति विशेषणं तथा तदंत विधिश्च स्यात् णौ ण्यन्ते न ण्यन्ते एतदर्थकम् अणौ इति उक्तम् तेन णिचि अनुत्पन्ने यः कर्ता तस्य कर्मत्वं न तु प्रयोजककर्तृ समानाधिकरण प्रयोज्यस्य अर्थात् यस्मिन् एकस्मिन् कारके प्रयोज्यम् अस्ति प्रयोजक कर्तृत्वम् अपि अस्ति द्वयोः एकाधिकरणता तत्र कर्मसंज्ञा निषेधात् अनन्त्यम् इति उक्तम् प्रत्युदाहरणं दर्शितं गमयति देवदत्तो यज्ञदत्तं तम् अपरः प्रयुङ्क्ते
गमयते देवदत्तेन यज्ञदत्तं विष्णुमित्रः इति देवदत्तस्य कर्मसंज्ञा निषेधे तात्पर्यम्। अत्र यज्ञदत्तः गच्छति, तं गच्छन्तं यज्ञदत्तं देवदत्तः प्रेरयति, प्रेरयन्तं देवदत्तं विष्णुमित्रः प्रेरयति इति भावः। अत्र प्रयोज्यकर्ता यज्ञदत्तः, प्रयोजककर्ता देवदत्तः, विष्णुमित्रे केवलं प्रयोजकत्वम् एव अस्ति। देवदत्ते प्रयोज्यत्वम् अपि समागतम्। देवदत्ते कर्मसंज्ञा प्राप्नोति, परन्तु प्रकृते अणौ इति उक्तत्वात् देवदत्तस्य कर्मसंज्ञा निर्दिष्टा, तेन कर्तृकरणयोः तृतीया इति तृतीया विभक्तिः। यज्ञदत्त कर्मक गमनानुकूल देवदत्त कर्तृक व्यापानानुकूल विष्णुमित्र कर्तृक व्यापारः इति शाब्दबोध भवति इति नागेशेन उक्तम्। इत्थं सूत्रस्य अर्थः उपस्थापितः। नागेशदिशा सूत्रं व्याख्यातम्। अधुना पाठ्यस्य सारांशः उपस्थाप्यते। गतिबुद्धिसूत्रेण कर्मसंज्ञा विधीयते। गत्यर्थक धातूनां योगे अणिजन्त अवस्थायां यः कर्ता णिजन्ते स कर्मसंज्ञो क भवति। प्रत्यवसानं भक्षणं बुद्धिः ज्ञानं। गति बुद्धि प्रत्यवसानार्थपदेन गत्यर्थकाः ज्ञानार्थकाः भक्षणार्थाः धातवः संगृहीताः। शब्दकर्म इत्यत्र कर्मपदं कारकपरं न तु क्रियापरं। प्राचीन वैयाकरणानां मते गतिबुद्धिसूत्रं विध्यर्थम्। नागेशभट्टस्य मते गतिबुद्धिसूत्रं नियमार्थं। देशकालादिभिन्नं कर्म यत्र न संभवति तद अकर्मकं। गत्यर्थकादि धातूनां योगाभावे अणौ कर्मसंज्ञा न भवति। अतः पाचयति योदनं देवदत्तेन इत्यत्र देवदत्त इति प्रयोज्यकर्तरि न कर्मसंज्ञा। प्रयोजककर्तृसमानाधिकरण प्रयोज्यस्य कर्मसंज्ञा न भवति इति शम्।